रामस्य कथा सर्वे जानन्ति। देशव्यापी जनाः अस्माकं प्रदेशे त्रेतायुगे रामः आगतवान् आसीत्, अत्र पूजां कृतवान्, अत्र विश्रान्तिं स्वीकृतवान्, अत्र राक्षसहननं कृतवान् इति कथाः वदन्ति। इदानीम् अस्माकं समीपे तादृशी एका कथा अस्ति। इत्युक्ते एषा कथा अत्र अक्षरं मध्ये न अभवत्, किन्तु कर्णाटकात् किञ्चित् दूरे सेतुसमुद्रम् इति एकः प्रदेशः अस्ति। तत्र तस्मिन् समये किम् अभवत्, रामलक्ष्मणौ वानरसेना सहित तत्र किं कृतवन्तः इति इदानीं पश्यामः। तृतीय कक्षೆಯ ಏಕಲವ್ಯ ಗಣದ ಮಕ್ಕಳು ರಾಮ ಲಕ್ಷ್ಮಣ ವಾನರ ಸೇನೆಯಾಗಿ ಇದೀಗ ನಿಮ್ಮ ಮುಂದೆ ಬರ್ತಾ ಇದ್ದಾರೆ. एषः महान् समुद्रः अस्ति, कथं वयं लङ्कादेशं गन्तुं शक्नुमः? एषः समुद्रराजः गर्वं प्रदर्शयति, तस्य गर्वभङ्गं करिष्यामः। समुद्रराजा, अहम् एकेन बाणेन समग्रं समुद्रं शुष्कं करिष्यामि, मम कृते मार्गं कल्पयतु। श्रीरामचन्द्र, क्षम्यताम्, भवान् साक्षात् देवः अस्ति, अहं भवतः सहायं करिष्यामि। तर्हि मार्गं कल्पयतु, जलं न्यूनं करोतु। तथा कर्तुं न शक्यते, जलप्राणिनः मरणं प्राप्नुवन्ति, क्षम्यताम्। तर्हि किं कुर्मः? भवन्तः सेतुनिर्माणं कुर्वन्तु, अहं साहाय्यं करिष्यामि। मम कारणतः बाधः तु न भविष्यति। अहं भवन्तौ उभौ अपि भुजे स्थापयामि, तदनन्तरम् उड्डयनं करिष्यामि, चिन्ता मास्तु। तथा कथं शक्यते? वयं तु बहुकोटिः वानराः स्मः, सर्वे कथं गन्तुं शक्यामः? वयं सेतुनिर्माणं करिष्यामः, लङ्का इतः बहु दूरे नास्ति, सर्वे वानराः मिलन्ति चेत् सेतुनिर्माणं सरलतया भविष्यति। महाराज, चिन्ता मास्तु, अहं सेतुनिर्माणस्य नायकः भविष्यामि। सम्यक् नल रामचन्द्र, एषः नलः, एतस्य पिता विश्वकर्मा, तस्य विशिष्टः वरः अस्ति। एषः जले किमपि वस्तु स्थापयति चेत् तत् जले न निमज्जति, जलस्य उपरि प्लवते। अस्तु, तर्हि वयं कार्यस्य आरम्भं करिष्यामः। सर्वे कपिवीराः शृण्वन्तु, भवन्तः महाशिलाः, वृक्षाः इत्यादीन् आनीय नलस्य हस्ते स्थापयन्तु, सः सेतुनिर्माणं करिष्यति। एतेन मार्गेण सेतुनिर्माणं भवति चेत् साक्षात् लङ्कां प्राप्नुं शक्नुमः। आनयन्तु, वृक्षान् शिलाः च समुद्रे स्थापयामः। लक्ष्मण, सेतुनिर्माणकार्यं प्रचलतु, अहं शिवस्य पूजां कर्तुम् इच्छामि, सिकताभिः शिवलिङ्गस्य निर्माणं करोतु। आगच्छतु अग्रज, अहं पुष्पाणि अपि आनयामि। कपयः रामसेवा पुण्यं लब्धम् अस्ति, सर्वशिलासु राम इति लिखित्वा समुद्रे स्थापयिष्यामः। आञ्जनेयः सम्यक् उक्तवान्, तथैव करिष्यामः। आनयन्तु, रामनाम लिखित्वा समुद्रे स्थापयन्तु। जय श्रीराम। जय श्रीराम।
तम् आह्वयतु। सत्यं, सः समुद्रमध्ये किं करोति? अहम् आह्वयामि। जय श्रीराम। श्रीरामसेवकेषु अग्रेसरः आञ्जनेयः। भवान् मम समीपे आगतवान्, मम भाग्यम्। श्रीरामचन्द्रः भवन्तम् आह्वयति, आगच्छतु। भवान् किमर्थं समुद्रस्य तीरम् आगत्य पुनः जले पतति? मम तु बहु शक्तिः नास्ति, परन्तु रामकार्यं करणीयम् इति इच्छा, अतः अहं सिकतासु पतामि। तत् नीत्वा रामसेतोः निर्माणार्थं समुद्रे स्थापयामि। भवतः भक्तिः अद्भुता अस्ति। भवतः भक्तिं सर्वे जनाः बहुकालपर्यन्तं स्मरेयुः। अतः अहं भवतः शरीरे रेखात्रयं रचयिष्यामि। रामचन्द्र, अस्माकं कपिवीराः सेतुं रचितवन्तः। वयं लङ्कां गच्छामः। अहं रामलक्ष्मणौ मम भुजे स्थापयित्वा नेष्यामि। कृपया उपविशतु। तथैव भवतु। विभीषण, मार्गं दर्शयतु। यावत् शीघ्रं लङ्कातः सीतायाः विमोचनं करणीयम्। एवम् आगच्छन्तु सर्वे, लङ्कां गच्छामः। अहं मार्गं दर्शयिष्यामि। इदानीं रामसेना लङ्कां गच्छति। सर्वं शुभं भविष्यति। रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीतायाः पतये नमः। जय श्रीराम, जय जय श्रीराम। नाटके भागं गृहीतवन्तः बालकाः स्मयनः, विष्णु, वहिनः, आरवः, विद्वत्ताम, विजयसारथी, उद्दिश्य, पार्थ, गणेशः, मन्वितः।